नमो नमः सर्वेभ्यः सुहृद्भ्यः। सिद्धान्तकौमुद्याः भवादिप्रकरणस्य अद्य त्रयोदशाधिकशततमे पाठे समेषां भवतां सुहृदां स्वागतम् अस्ति। विगते पाठे संज्ञायाः कारिकालत्वात् इत्यादि कारिकापञ्चकं संक्षेपतया पूर्णरूपेण व्याख्यातम्। इदानीं ततोऽग्रे अण रण इत्यादि धातून् आरभ्य केषाञ्चित् धातूनां रूपाणि निगद्यन्ते। तथा हि ग्रन्थः अस्ति। अथ क्रम्यन्तास्त्रिंशत् परस्मैपदिनः। इतः पूर्वं दश धातवः अनुनासिकान्ताः आत्मनेपदिनः प्रोक्ताः। घिणिम् आरभ्य कमुकान्तौ इत्येतत् पर्यन्तम्। अग्रे 30 धातवः सन्ति। एतेपि सर्वे अनुनासिकान्ताः सन्ति, किञ्च एते परस्मैपदिनः सन्ति। अनुदात्तेत्वाभावात्, स्वरितेत्वाभावात्, ङित्वाभावात्, यित्वाभावात् च शेषात् कर्तरि परस्मैपदम् इत्यनेन परस्मैपदसंज्ञकाः प्रत्ययाः एभ्यः धातुभ्यः उत्पद्यन्ते। तत्र अण रण वण भण मण कण क्वण व्रण भ्रण ध्वण शब्दार्थाः एते धातवः शब्दे अर्थे विद्यन्ते। तेषां तेषां प्राणिनां वा वाद्ययन्त्रादीनां वा ध्वनौ शब्दने एते धातवः सन्ति। तत्र भण धातुः प्रसिद्धः अस्ति लोके। भणति, भणति, वदति, कथयति। नेपाली भाषायां भन धातोः प्रयोगः प्राचुर्येण भवति। भन्नुहोस् अर्थात कथय, के भन्नुहुञ्च अर्थात किं कथयति भवान्। भन धातोः प्रयोगः अस्ति। तत्र नकारः श्रूयते, अत्र णकारः अस्ति। क्रमशः एतेषां धातूनां रूपाणि उच्यन्ते। प्रथमः अण धातुः। अस्य लटि लकारे अणति, अणतः, अणन्ति। लिटि लकारे आण, आणतुः, अणुः। धातोर्लिटि द्वित्वे पूर्वस्य अभ्यास संज्ञायां तत्र हलः अणकारस्य लोपे अत आदेः इति अभ्यासस्य अकारस्य दीर्घादेशे। पुनः आकारस्य उत्तरखण्डस्य अकारस्य च सवर्णदीर्घे आण इति रूपं भवति। लुटि अणिता, अणितारौ, अणितारः, अणितासि, अणितास्थः, अणितास्थ परस्मैपदे रूपाणि सन्ति। लृटि अणिष्यति, अणिष्यतः, अणिष्यन्ति। लोटि अणतु, अणतात्, अणताम्, अणन्तु। लङि अणधातुः अजादिः अस्ति, अतः अडागमं बाधित्वा आडागमो भवति। आटश्च इति आकारस्य आगमस्य धातोश्च अकारस्य वृद्धौ
आकारादेशो भवति। अतः लङि रूपं भवति आणत्, आणताम्, आणन्। विधिलिङि अणेत्, अणेताम्, अणेयुः। आशीर्लिङि अण्यात्, अण्यास्ताम्, अण्यासुः। लुङि आणीत्, आनिष्टाम्, आनिषुः। लृङि आनिष्यत्, आनिष्यताम्, आनिष्यन्। अग्रे अस्ति रण धातु। रण धातोः रूपाणि लटि रणति, रणतः, रणन्ति। रणनं, रणनं प्रसिद्धं शब्दनं। लिटि रराण, रेणतु, रेणुः। यत्त्वाभ्यास लोपो भवतः कित्सु लिट्सु। किंच सेति थलि। रराण रेणतु रेणुः, रेणिथ रेणतु रेण। रराण ररण, रेणिव रेणिम। लुटि रणिता, लृटि रणिष्यति, लोटि रणतु। लङि अरणत्, विधिलिङि रणेत्। आशीर्लिङि रण्यात्, रण्यास्ताम्, रण्यासुः। लुङि रूपद्वयम्। अकारस्य विकल्पेन वृद्धिविधानात्। अतो हलादेर् लघोः इति सूत्रेण। वृद्धिपक्षे अराणीत्, अराणिष्टाम्, अराणिषु। वृद्ध्यभावे अराणीत्, अराणिष्टाम्, अराणिषु। लृङि अरणिष्यत्। अग्रे वण धातुः वर्तते, वकारादि, दन्त्योष्ठ्यादि। वकारस्य दन्तोष्ठम्। वकारादित्वात् अस्य लिटि एत्वाभ्यास लोपौ न भवतः, न शश दद वादिगुणानाम् इति निषेधात्। अतः अस्य रूपाणि लटि वणति, लिटि ववाण, ववणतु, ववणुः। लुटि वणिता, लृटि वणिष्यति, लोटि वणतु। लङि अवणत्, विधिलिङि वणेत्। आशीर्लिङि वण्यात्। लुङि अवाणीत्, अवणीत्। रूपद्वयम्। लृङि अवणिष्यात्। अग्रे आयाति भण धातुः। अयं प्रयोग बहुलः। लटि भणति। काव्येषु संस्कृते अपि अस्य धातोः प्रयोगः प्राचुर्येण दृश्यते। लिटि बभाण, बभणतु, बभणुः। यत्त्वाभ्यास लोपौ न भवतः, यतो हि लीणनिमित्तादेशादिकं भवति। अभ्यासे बकारस्य जस्त्वेन बकारो भवति। तत्र लिट् निमित्तं वर्तते। लिटि परे द्वित्वं भवति। द्वित्वे पूर्वस्य अभ्यास संज्ञा। अभ्यासे अभ्यासे चर्च इति जस्त्वम्। अतः अत्र एत्वाभ्यास लोपौ न भवतः। बभाण, बभणतु, बभणुः। बभणिथ, बभणतु, बभण। बभाण, बभण, बभणिव, बभणिम। लुटि भणिता, लृटि भणिष्यति, लोटि भणतु। लङि अभणत्, विधिलिङि भणेत्। आशीर्लिङि भण्यात्। लुङि रूपद्वयम्। वृद्धिपक्षे अभाणीत्, वृद्ध्यभावे अभणीत्। लृङि अभणिष्यत्। अग्रे अस्ति मण धातुः। लटि मणति, लिटि ममाण मेणतु, मेणुः। लुटि मणिता, लृटि मणिष्यति, लोटि मणतु। लङि अमणत्, विधिलिङि मणेत्। आशीर्लिङि मण्यात्। लुङि अमाणीत्, अमणीत्। लृङि अमणिष्यात्। कण धातुः। लटि कणति,
लिटि चकाण चकणतु चकणुः अत्रापि अभ्यासे चर्च इति चर्त्वसत्वात् हेत्वाभ्यास लोपो न भवतः। लुटि कणिता लृटि कणिष्यति लोटि कणतु लङि अकणत् विधिलिंगि कणेत् आशीर्लिंगि कण्ड्यात् लुङि अकणीत् अकणीत् लृङि अकणिष्यात्। कण इत्यनन्तरं कोण धातुः वर्तते अयमपि प्रसिद्धः कोणनं कोणनं रणनं शब्दने अर्थे। लटि क्वणति लिटि चक्वण चक्वणतु चक्वणुः लिटि क्वणिता लिटि क्वणिष्यति लोटि क्वणतु लङि अक्वणत् विधिलिंगि क्वणेत् आशीर्लिंगि क्वण्ड्यात् लुङि अक्वाणीत् अक्वणीत् लृङि अक्वणिष्यत्। कोण इत्यग्रे व्रण धातु वर्तते। लटि व्रणति लिटि वव्रण वव्रणतु वव्रणुः वादित्वात् संयोग शत्वाच्च हेत्वाभ्यास लोपो न। लुटि व्रणिता लृटि व्रणिष्यति लोटि व्रणतु लङि अव्रणत् विधिलिंगि व्रणेत् आशीर्लिंगि व्रण्यात् लुङि अव्रणीत अव्रणीत लृङि अव्रणिष्यात्। अग्रे अस्ति भ्रण लटि भ्रणति लिटि बभ्रण बभ्रणतु बभ्रणुः लुटि भ्रणिता लृटि भ्रणिष्यति लोटि भ्रणतु लङि अभ्रणत् विधिलिंगि भ्रणेत् आशीर्लिंगि भ्रण्यात् लुङि अभ्रणीत अभ्रणीत लृङि अभ्रणिष्यात्। ध्वण लटि ध्वणति लिटि दध्वण दध्वणतु दध्वणुः लुटि ध्वनिता लृटि ध्वनिष्यति लोटि ध्वणतु लङि अध्वणत् विधिलिंगि ध्वणेत् आशीर्लिंगि ध्वण्यात् लुङि अध्वणीत अध्वणीत लृङि अध्वनिष्यात्। एकैकं रूपम् उक्तमस्ति अणति रणति वणति वकारादित्वात् हेत्वाभ्यास लोपो न। वण धातुः वकारादि अतः लिटि हेत्वाभ्यास लोपस्य निषेधो भवति। न शश दद वादिगुणानाम् इति अतः रूपम् अस्ति ववर्णतुः खलि च सेटि इत्यस्यापि निषेधः ववर्णितः। धनिरपि कैश्चित् पठ्यते अत्र शब्दार्थेषु धातुषु मध्ये धन धातुः अपि केषाञ्चित् मतेन पठनीयः। तेषां मते धन धातुः रूपं लटि धणति लिटि दधण दधणतुः लुटि धणिता लृटि धणिष्यति लोटि धणतु लङि अधणत् विधिलिंगि धणेत् आशीर्लिंगि धण्यात् लुङि अधाणीत अधणीत लृङि अधणिष्यात्। औण्ड्रि अपनयने अपनयने अर्थे वर्तते औण्ड्रि धातुः अयं ऋदित् अस्ति तस्य फलं नागलोपि शाश्वतदिताम् इति चङ्परेणौ उपधाया ह्रस्वस्य निषेधः। अस्य धातोः रूपाणि लटि ओणति ओणति अर्थात अपनयति लिटि ओण धातुः इजादिः गुरुमान् वर्तते अतः इजादेश्च गुरुमतो नृच्छः इति आम् प्रत्ययो भवति। आमः इति लिटो लुकि ओणाम् धातोः क्रिलिट् भूलिट् अस्लिट् इत्येतेषां त्रयाणाम् अनुप्रयोगे
क्रीलिट् इत्यनुप्रयोग पक्षे ओणांचकार, भूलिट् इत्यनुप्रयोगे ओणाम बभूव, अश्लिट् इत्यनुप्रयोगे ओणामास। लुटि ओणिता, लिटि ओणिष्यति, लोटि ओणतु, लङि आडागमे आटश्च इति वृद्धौ औणत्, विधिलिङि ओणेत्, आशीर्लिङि ओण्यात्, लुङि औणीत्, लृङि औणिष्यात्। शोण्ड्रि वर्णगत्योः द्वौ अर्थौ वर्तेते। एकः वर्णः, वर्णकरणम्, अपरः गतिः। द्वयोः अर्थयोः अयं धातुः। लटि शोणति, शोणवर्णं करोति, शोणति। लिटि शुशोण, शुशोणतु, शुशोणु। लुटि शोणिता, लिटि शोणिष्यति, लोटि शोणतु, लङि अशोणत्, विधिलिङि शोणेत्, आशीर्लिङि शोण्यात्, लुङि अशोणीत्, लृङि अशोणिष्यत्। श्रोण्ड्रि संघाते, संघाते अर्थे वर्तते। अयमपि हृदित् अस्ति। अत्र रेफः विशेषः। शोण धातोः रेफः नास्ति, अत्र षकारात् परः रेफः वर्तते। लटि श्रोणति, लिटि शुश्रोण, शुश्रोणतु, शुश्रोणु, लुटि श्रोणिता, लिटि श्रोणिष्यति, लोटि श्रोणतु, लङि अश्रोणत्, विधिलिङि श्रोणेत्, आशीर्लिङि श्रोण्यात्, लुङि अश्रोणीत्, लृङि अश्रोणिष्यत्। तथैव श्लोण्ड्रि च वर्तते। अत्र रेफस्य स्थाने लकारः अस्ति। लटि श्लोणति, लिटि शुश्लोण, लुटि श्लोणिता, लिटि श्लोणिष्यति, लोटि श्लोणतु, लङि अश्लोणत्, विधिलिङि श्लोणेत्, आशीर्लिङि श्लोण्यात्, लुङि अश्लोणीत्, लृङि अश्लोणिष्यत्। शोणादयस्त्रयः अमी तालव्योष्मादयः। एतेषां त्रयाणां धातूनां शोण्ड्रि, श्रोण्ड्रि, श्लोण्ड्रि आदि वर्णः षकारः तालव्यः वर्तते। ऊष्माणः सन्ति श श स हा हा शल ऊष्माणः, तेषु तालव्यः यः षकारः स आदि वर्तते, न मूर्धन्यः नापि दन्त्यः। अत्र भवतु अत्र पाठविरामः। ओम शांति शांति शांति।